सहस्राशेर्षा पुरुषः सहस्राक्षः सहस्रापात् स भूमिग्नो सर्वतस्क्रत्वाद्यातिष्ठद्दशाङ्गुलम् पुरुष एवेदग्नो सर्वं यद् भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येन तिरोहते एतावानस्यामाहे मातोऽध्याया दुश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध उदयेत् पुरुषः पादो स्वेहा भवत् पुनः तातो विश्वं वक्रामश्चासनानस्तने अभे ततो विराड जायत विराजो अधिपुरुषः सा जातो अत्यारिच्याता पश्चात् भूमिमतो पुरः तस्मादज्ञाचर्बाहुतः संरोतं वृषदाज्यम् पशुगुस्तागुश्चकरे वायव्यानारण्या ग्राम्याश्च ये तस्मादज्ञाचर्बाहुतारोचः सामा निजज्ञिरे छन्दाग्गोसे जज्ञिरे तस्माद्याजस्तस्मादजायत तस्मादश्वा अजायन्ता एके चो भयादातः गावो जज्ञिरे तस्मास्तस्माज्जाता अजावयाः त्वं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयाजन्त साध्यारोषायश्च ये यत्पुरुषं जादादुःखाते दाव्यकल्पयन् मुखं केमस्यासेत्यं बाहो केमोरुपादा।